अथ षष्ठः सर्गः। शरभङ्गे दिवम् प्राप्ते मुनिसङ्घाः समागताः अभ्यगच्छन्त काकुत्स्थम् रामम् ज्वलिततेजसम्। वैखानसावालखिल्याः सम्प्रक्षाळामरीचिपाः अश्मकुट्टाश्च बहवः पत्राहाराश्च तापसाः। दन्तोलूखलिनश्चैव तथैवोन्मज्जकाः परे गात्रशय्या अशय्याश्च तथैवानवकाशिकाः। मुनयः सलिलाहारा वायुभक्षास्तथा परे आकाशनिलयाश्चैव तथा स्थण्डिलशायिनः। तथोर्ध्ववासिनो दान्तास्तथार्द्रपटवाससः सजपाश्च तपोनिष्ठास्तथा पञ्चतपोन्विताः। सर्वे ब्राह्म्याश्रया युक्ता दृढयोगसमाहिताः शरभङ्गाश्रमे राममभिजग्मुश्च तापसाः। अभिगम्य च धर्मज्ञा रामम् धर्मभृताम्बरम् ऊचुः परमधर्मज्ञमृषिसङ्घाः समागताः। त्वमिक्ष्वाकुकुलस्यास्य पृथिव्याश्च महारथः प्रधानश्चापि नाथश्च देवानाम् मघवानिव। विश्रुतस्त्रिषु लोकेषु यशसा विक्रमेण च पितृव्रतत्वम् सत्यम् च त्वयि धर्मश्च पुष्कलः। त्वामासाद्य महात्मानम् धर्मज्ञम् धर्मवत्सलम् अर्थित्वान्नाथ वक्ष्यामस्तच्च नः क्षन्तुमर्हसि। अधर्मः सुमहान्नाथ भवेत्तस्य तु भूपतेः यो हरेद्बलिषड्भागम् न च रक्षति पुत्रवत्। युञ्जानस्वानिव प्राणान् प्राणैरिष्टान् सुतानिव नित्ययुक्तः सदा रक्षन् सर्वान् विषयवासिनः। प्राप्नोति शाश्वतीम् रामकीर्तिम् स बहुवार्षिकीम् ब्रह्मणस्थानमासाद्य तत्र चापि महीयते। यत्करोति परम् धर्मम् मुनिर्मूलफलाशनः तत्र राज्ञश्चतुर्भागः प्रजाधर्मेण रक्षतः। सोऽयम् ब्राह्मणभूयिष्ठो वानप्रस्थगणो महान् त्वन्नाथो नाथवद्राम राक्षसैर्हन्यते भृशम्। एहि पश्य शरीराणि मुनीनाम् भावितात्मनाम् हतानाम् राक्षसैर्घोरैर्बहूनाम् बहुधावने। पम्पानदीनिवासानामनुमन्दाकिनीमपि चित्रकूटालयानाम् च क्रियते कदनम् महत्। एवम् वयम् न मृष्यामो विप्रकारम् तपस्विनाम् क्रियमाणम् वने घोरम् रक्षोभिर्भीमकर्मभिः। ततस्त्वाम् शरणार्थम् च शरण्यम् समुपस्थिताः परिपालय नो राम बध्यमानान् निशाचरैः। परा त्वत्तो गतिर्वीर पृथिव्याम् नोपपद्यते परिपालय नः सर्वान् राक्षसेभ्यो नृपात्मजा। एतच्छ्रुत्वा तु काकुत्स्थस्तापसानाम् तपस्विनाम् इदम् प्रोवाच धर्मात्मा सर्वानेव तपस्विनः। नैवमर्हथ माम् वक्तुमाज्ञाप्योऽहम् तपस्विनाम् केवलेन स्वकार्येण प्रवेष्टव्यम् वनम् मया। विप्रकारमपाक्रष्टुम् राक्षसैर्भवतामिमम् पितुस्तु निर्देशकरः प्रविष्टोऽहमिदम् वनम्। भवतामर्थसिद्ध्यर्थमागतोऽहम् यदृच्छया तस्य मेयम् वने वासो भविष्यति महाफलः। तपस्विनाम् रणे शत्रून् हन्तुमिच्छामि राक्षसान् पश्यन्तु वीर्यमृषयः सभ्रातुर्मे तपोधनाः। दत्त्वा वरम् चापि तपोधनानाम् धर्मे धृतात्मा सह लक्ष्मणेन तपोधनैश्चापि सहार्य दत्तः सुतीक्ष्णमेवाभिजगाम वीरः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे षष्ठः सर्गः।